ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम् दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छ्वास्वा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्यै नमो नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसन्नैवं छन्दयामास संदरैः स्तावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः।